अंबास्तोत्रं स्वामी विवेकानन्दरचितं। का त्वं शुभकरे सुखदुःखहस्ते आगूनितं भवजलं प्रबलोर्मिभङ्गैः शान्तिं विधातुमिह किं बहुधा विभक्रां मतः प्रयत्नपरमासि सदैव विश्वे सम्पादयत्यविरतं त्वविरामवृता या वै स्थिता कृतफलं त्वत्कृतस्य नेत्री सा मे भवत्वनिनिधनं वरदा भवानी जानान्यहं ध्रुवमिदं द्रुतकर्मपाशा को वा धर्मः किमकृतं क्वः कपाललेखः क्विं वा दृष्टं फलमिहास्ति हिं यां विना भोः इच्छापाशैर्नियमिता नियमाः स्वतन्त्रैः यस्या नेत्री भवति सा शरणं ममाद्या सन्तानयन्ति जलधिं जनिमृत्युजालां सम्भावयन्ते विकृतं विभग्रम् यस्यां विभूतय इहामितशक्तिपालाः नाश्रित्य तां वदकृतशरणं व्रजामः मित्रे रिपो त्वविषमं तव पद्मनेत्रं स्वस्ते दुस्ते त्वविततं तव हस्तपातः मृत्युच्छाया तव दया त्वमुतं च मातः मां मुच्यन्तु परमे शुभदृष्टयस्ते क्वाम्बा सर्वा क्व गणनं मम हीनबुद्धेः दत्तुं दोर्भ्यामिव मतिर्जगदेकदार्तिं श्रीसञ्चित्यं सुचरणमभयपतिष्ठं सेवासारैरभिनुतं शरणं प्रपद्ये या मम जन्म विनयत्यति दुःखमार्गे हि आं संसिद्धेः स्वकलितैर्ललितैर्विलासैः या मे बुद्धिं सुविदधे सततं धरण्यं साम्बा सर्वा मम गतिः सफले फले वा इति अम्बास्तोत्रं सम्पूर्णम्।